अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावां बुद्धमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां यथाययो श्रीपतितां समीं कदाचिदप्याशु दरिद्रवर्य मूकश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कालिकनिकाक्षपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौलिरजरत्नकान्ति सरिद्विराजझषकन्यकाभ्यां नृपद्वदाभ्यां दत्तलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरां पराभ्यां तापात्रयाहीन्द्रखगेश्वराभ्यां ध्यान्याप्तिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां क्षमादिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमादवाङ्घ्रिस्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगरुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशागराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीं कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कालिकनिकाशपदहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौलिरजरत्नकान्ति सरिद्विराजझषकन्यकाभ्यां
नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्नकारार्कपराभ्याम् प्रिया हि त्रिखगेश्वराभ्याम् जड्यातिसंशोषणवाडवाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् शमादिषट्कप्रदवैभवाभ्याम् समाधिदानव्रतदीक्षिताभ्याम् रमाधवाङ्के स्थिरभक्तिकाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वाचापराणाखिलेष्टताभ्याम् स्वाहा सहायाक्षदुरन्धराभ्याम् स्वान्ता च भावा प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पाव्रजगरुडाभ्याम् विवेकवैराग्यनिधि प्रदाभ्याम् बोधप्रदाभ्याम् कृतमोक्षताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्याम् गुरुभक्तिताभ्याम् वैराग्यसाम्राज्यः पूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् विद्ववाराक्षिदिशागराभ्याम् दौर्भाग्यनामा कुलमालिकाभ्याम् दूरीकृतानां प्रविपतिताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् आययो श्रीपतितां समीयो कदाचिदप्याशु धरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् लालीकनीकाशपदाभ्याम् नानाविमोहादिनिवारिकाभ्याम् नमाजनाभीष्टपति प्रदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् आलिमूली प्रजरत्नकान्ति सरिद्विराजकन्यकाभ्याम् नृपद्वदाभ्याम् नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपादकारार्कपराभ्याम् प्रापाद्रियाहीन्द्रकवीश्वराभ्याम् जाड्यातिसंशोषणवाडवाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् शमानिषट्कप्रदवैभवाभ्याम् समाधिदानव्रतदीक्षिताभ्याम् प्रमादमग्रे स्थिरभक्तिकाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वाचापराणाखिलेष्टताभ्याम् स्वाहा सहायाक्षदुरन्धराभ्याम् स्वान्ता च भावा प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगरुडाभ्याम् विवेकवैराग्यनिधि प्रदाभ्याम् बोधप्रदाभ्याम् कृतमोक्षताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नमो
नमो नमः श्रीगुरुपादुका